ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। श्री भगवान् उवाच, ऊर्ध्वमूलमधासाभामस्वत्थं प्राहुरव्ययां छन्दांसि यस्य पर्णानि यस्तं वेदस वेदवेत् अदाश्चूर्ध्वां प्रसृतास्तस्य शाखा गुणा प्रवृद्धा विषया प्रवाणा अदाश्चमूलान्यनुसन्दधाने परमानुवन्दिनि मनुष्यलोके नारूपमस्येहतदुपलभ्यते नान्तु न चादेर्न च सम्प्रतिष्ठा अस्वार्थमेनं सुविरूढमूलम् आदङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यां यस्मिन् गतानानि वर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ते प्रसृता पुराणे निरमानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्तमूढा पदमव्ययन्त न तद्भाषयति सूर्यो न स शङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूताशनातनः मनःसत्तानीन्द्रियाणि प्राकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाभिक्रामते स्वरः गृहीत्वेदानि शय्याति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रदनं ग्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते पुत्रानन्दं कृतं पापे गुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्मितं यतन्तो व्याकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यागतं तेजो जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं वामाविषयाद भूतानि धारयाम्याहमोचता उष्णामे चौषधि सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्ता वदामन्नं च दुर्विधम् सर्वास्य चाहं हृदि सान्निविष्टो मत्तः स्मृतिर्व्या नमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वैर्दविदेव चाहं वायुतो पुरुषो लोके शरश्चाक्षर एव च शरः सर्वाणि भूतानि भूतस्थोक्षर उच्यते उत्तमः पुरुषस्त्वन्या परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्त्य व्याय ईश्वरः।